ष्टामलक्ष्मीं नाशयाम्यः आपूमी गृहाद्वारान् दुरादर्शां नित्यपुष्टाङ्गीश्वरे सर्वभूतानां काम्यापक्वैप्रियं मनस कामकामूलिं सत्यमशीमहि पशूनां रूपमन्नक्षमहीं श्रीप्रयतां यशः

आच छतन ने मौना न हते मवा कौ कायतनया निस्क्या विश्वानि नाम कथा नाथवे संगंधना भादिताति फलसि भव्य अत्र वन्नना ब्राह्मणो अनुदंधो तुना रोहा पुनना चितन उच्चारणम न प्रमति भन्ते परम सत्त आदि सरत कर जनन पुहान विश्वा श्यामके बोधिदिता भक्ति సందేశం సందేశ్వా జన్మ